साक्षान्मूलप्रमाणाय विष्णोरमित तेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अमन्दान् स्तोमान् प्रभारे मनीषा सिन्धावधिक्षियतो भाव्यस्य यो मे सहस्रममीमीत सवानतूर्तो राजाश्रव इच्छमानः शतं राज्ञो नाधामानस्य निष्काञ्छतमश्वान् प्रजातान् सद्य आदम् शतं कक्षीवान् असुरस्य गोनान् दिविश्रवोजरमातातान् उपामाश्यावास्वनयेन दत्ता वधूमन्तो दशरथासो अस्थुः षष्टिः सहस्रमनुगव्यमागात्सनत्कक्षीवान् अभिपित्वे अह्नाम् चत्वारिंशद्दशारथस्य शोणाः सहस्रस्याग्रे श्रेणिम् नयन्ति मदच्युतः कृशनावातो अत्यान् कक्षीवन्त उदामृक्षन्त पज्राः पूर्वामनुप्रजातिमादा देवस्त्रीन् युक्तान् अष्टावलिधाः यशोगाः सुबन्धा भोजे विश्याः इव व्रा अनस्वन्तश्रव ऐषन्त पज्राः आगाधिता परिगधिता या काशीके वजङ्गाहे ददाति मह्यं यादूरीयाशूनां भोज्या आशता उपोपमे परा आमृषमामे दभ्राणी मन्यथाः सर्वाहमस्मि रोमशा गन्धारीणामिवाविका ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।